श्रीकृष्ण त्वत्पदोपासनम् अभयतमं बद्धमित्यार्तदृष्टेः मर्तस्यार्तस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यत्तावत् त्वत्प्रणीतान् इह भजन विधिनास्तितो मोहमार्गे धावन् अप्यावृताक्षः स्खलति न कुहचित् देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि जात्यापीह श्वपाकः त्वयि निहितमन कर्म वाक् इन्द्रियार्थप्राणो विश्वं पुनीतेन तु विमुखमना त्वत्पदात् विप्रवर्यः भीतिर्नाम द्वितीयाद्भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथाशक्ति बुद्ध्या निरुन्ध्यां माया विद्धेतु तस्मिन् पुनरपि न तदा भाति मायादिनादम् तत्त्वां भक्त्या महत्या सततमनुभजन् ईश भीतिं विजह्याम् भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाध्ये पुण्यभाजां श्रिय इव जगदि श्रीमदां सङ्गमेन तत्सङ्गो देव भूयान्मम खलु सततं तन्मुखात् उन्मिषद्भिः त्वन्माहात्म्यप्रकारै भवति च सुदृढा भक्तिरुद्धूतपाप श्रेयो मार्गेषु भक्तौ अधिक बहुमति जन्म कर्माणि भूयो गायञ्चेमाणि नामान्यपि तदुभयत प्रद्रुतं प्रद्रुतात्मा उद्यद्दास कदाचित् कुहचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन् अयि कुरु करुणां लोकबाह्यश्चरेयम् भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमति त्वन्मया न्यायमानि त्वत्सेवायां हि सिद्ध्येत् मम तव कृपया भक्तिदार्ढ्यं विराग त्वत् तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव नो मुह्यञ्चुत्रिडाध्यैः भवसरणि भवै त्वत्निलीनाशयत्वात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदात् अप्रकम्पः इष्टानिष्टेषु तुष्टि व्यसनविरहितो मायिगात्वावबोधात् ज्योत्स्नापि त्वन्नखेन्दो अधिकशिशिरिदेनात्मना सञ्जरेयम् भूतेष्वेषु त्वदैक्य स्मृतिसमतिगदौ नातिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपा द्वित्सु भूयात् उपेक्षा
अर्चायां वा समर्चा कुतुकमुरुतरश्रद्धया वर्धतां मे त्वत्संसेवी तथापि द्रुतमुपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपम् क्षितिजलमरुदाध्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावली विवशगदीन् दुःखजाले क्षिपन्ति त्वन्माया माभिभूत् माम् अयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेति अवदत् अयि विभो सिद्धयोगी प्रबुद्धः दुःखानालोक्य जन्तुषु अलमुदितविवेकोऽहम् आचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वम् गुणचरितकथाद्युद्भवत् भक्तिभूमा मायामेनां तरित्वा परमसुखमये त्वत्पदे मोदिताहे तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान्. ಶ್ರೀ ಗುರುವಾಯೂರಪ್ಪ ಶರಣಂ.